श्री सोमेश्वर पंचक स्तोत्र विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु संदर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्चयः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु संदर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्चयः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो
मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इतिह यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इतिह यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा
रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं। योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणम्। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं। योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणम्। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि।
भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्वश्चयः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्वश्चयः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे।
भक्तानुग्रह हेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे भक्तानुग्रह हेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं
लिंगे हम सततम वसामि सकला नेतद्दि संबोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। भक्तानुग्रह हेतु नैव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं। योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु संदर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गे हम सततं वसामि सकला नेतद्दि संबोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। भक्तानुग्रह हेतु नैव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं। योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु संदर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे।
आश्चर्यं सुमनोहरं विलसितं लिंगे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिंगे हम सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे भक्तानुग्रह हेतु नैव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्चयः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिंगे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिंगे हम सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे भक्तानुग्रह हेतु नैव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्चयः आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्म वृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं
सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु संदर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु संदर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे।
नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गे हम सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गे हम सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते
पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटां शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्चयः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते पञ्चब्रह्मसुलक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटां शङ्करं सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत् भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्चयः आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा
रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा। सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया। केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत्। भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं। मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो मन्ये स्वयं केवलं। योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। विश्वं यत्र भवेद्विनीलमखिलं तल्लिङ्गमस्मिन् सदा। सत्यं ज्ञानमनन्तमद्वयमहो ब्रह्मस्फुटं दृश्यते। पञ्चब्रह्मसु लक्षणानि हि मुखैर्यः पञ्चभिर्दर्शयन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। नित्यं यत् परिपूर्णलक्षणमिदं यागन्तुकं न स्वकं मत्वेवं द्विमुखं न दर्शयति नो मन्ये स्फुटं शङ्करं। सत्यज्ञानसुखं मुखत्रयमिदं भक्तेषु सन्दर्शयन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। आश्चर्यं सुमनोहरं विलसितं लिङ्गे सुमूर्तिस्तुया। केनेयं घटिता नरेण न भवे दिशो हि तत्कारणं। लिङ्गेऽहं सततं वसामि सकला नेतद्दिशं बोधयन्। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। भक्तानुग्ररहेतुनेव खलु यो रूपः स्वरूपो भवत्। भक्तोद्धार इति यस्य सततं जागर्ति कीर्तिर्भुवि। भक्ति प्रीतिमनिन्दितां हृदि गतां स्पष्टं प्रकुर्मश्च यः। आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे। प्रत्यग्रूपतया चकास्ति सततं मद्रूपमेतत्परं। मत्वा पश्चिमदिङ्मुखोऽत्र हि शिवो
मन्ये स्वयं केवलं योगारूढवपुः स्वरूपममलं चिन्मुद्रया चादिशन् आस्ते सोमपुरे सुधर्मवृषभा रूढस्तमीशं भजे।